वंशी विभूषितकरान् नवनीरदाभात् पीताम्बरादरुणबिम्बफलादरोष्टात् पूर्णेन्दुसुन्दरमुखात् दरविन्दनेत्रात् कृष्णात् परं किमपि तत्त्वमहं न जाने। कृष्णात् परं किमपि तत्त्वमहं न जाने। नीलाम्बुजस्य मलकोमलाङ्गं सीतासमारोपितवामभागं पाणौ महाशायकचारुचापं नमामि रामं रघुवंशनाथं। नमामि रामं रघुवंशनाथम्। अद्य कालिदास जयंती अस्ति। सर्वेभ्यो नमो नमः। संस्कृत भारती ब्रजप्रांत द्वारा अस्मिन् अवसरे 22 जूनतः 30 जून पर्यन्तं व्याख्यानमाला प्रचलिष्यति। अद्य कालिदासस्य व्यक्तित्व कृतित्व विषये मम व्याख्यान अस्ति। अहं साहित्यव्याकरणस्य विद्यार्थी नास्मि, तथापि अस्माकं अनुजः धर्मेन्द्र महोदयस्य आग्रहपालनं करिष्यामि। संस्कृत साहित्याकाशे कविकुलगुरुः कालिदासः दैदीप्यमान नक्षत्रवत् अस्ति। कविता कामनी विलासः कालिदासः रससिद्धः कवीश्वर संस्कृत काव्य क्षेत्रे सर्वश्रेष्ठः अस्ति। एकस्मिन् श्लोक अस्ति, पुरा कवीनां गणना प्रसंगे कनिष्ठिकाधिष्ठित कालिदासा अद्यापि तत्तुल्य कवेरभावात् दनामिका सार्थवती बभूव। कालिदासस्य स्थितिकाल विषये विदुषां मध्ये मतवैभिन्यम् अस्ति। अस्यां स्थितौ अन्यकृतैरुल्लेखैः अनुमानेन च प्राचां कवीनां समयो व्यवस्थापनीयो भवति। अद्यावधि अन्वेषकाः अस्य कविकुलगुरु कालिदासस्य स्थितिकालविषये जन्मस्थानविषये च अन्वेषणं कुर्वन्ति। डॉक्टर पीटरसन, सर विलियम जोन्स आदि पाश्चात्य एवं अनेकाः भारतीय विद्वांसस्य मतानुसारेण ईस्वी पूर्व प्रथम शतके उज्जयिनी राज्यस्य सम्राट विक्रमादित्यस्य सत्तायाः तत्सभायां स्थितस्य कालिदासस्य स एव समय संभवति। एकं प्राचीनं श्लोकमपि अस्ति,
धन्वन्तरी क्षपणकामरसिंह शंकु वैतालभट्ट घटखर कालिदासा यातो वराहमिहिरो नृपते सभायां रत्नानि वररुचे नवविक्रमस्य। अर्थात धन्वंतरी, क्षपणक, अमर सिंह, शंकु, वैतालभट्ट, खटखर पर कालिदास, वराहमिहिर, वररुचिश्च विक्रमादित्यस्य सभाया नवरत्नानि आसीत्। अस्यानुसारेण ईस्वी पूर्व प्रथम शतके विक्रमादित्यस्य सभायां कालिदासस्य स्थितिम् आसीत्। कालिदासस्य स एव समयः सम्भवति। कालिदासस्य जन्मस्थानविषये अपि महान् मतभेदाः सन्ति। केचित् विद्वांसः अस्य जन्मस्थानं मिथिला मन्यते, केचित् उज्जैन्या मन्यते, केचन कश्मीरान्, अपरे बंगान् च तद्देशा माहुः। वयं तु पश्यामः मालवगणमुख्य विक्रमादित्य सभास्थस्य कालिदासस्य मालवा मुख्यनगरी उज्जयिनी एव स्थानम्। कालिदासस्य उज्जयिनीवर्णनं पक्षपातोपि पक्षमिमं समर्थयते। कालिदासेन यथा सूक्ष्मे क्षिप यावन्तीनां भौगोलिक स्थिति मेघदूते निबद्धा, सा तद्देशवासित्वे एव सम्भवति। एकया किंवदन्तिर्भिर्ज्ञायते यत् स यौवनस्य आरम्भे निरक्षरः मूर्खः आसीत्। पंडितानां छलेन परम विदुष्या विद्योत्तमः सह तस्य विवाहः कारितः, परन्तु स मूर्खोऽस्ति इति ज्ञात्वा विद्योत्तमा तां गृहात् निष्कासितवती। ततः कालिदास अध्ययने तल्लीना अभवत्। अपमानितश्च कालिकामाराध्य कविर्बभूव। कालीदेव्याः दासः कालिदासः इति नाम्ना प्रसिद्धो बभूव। विद्यां प्राप्य यदा पुनः स गृहम् आगच्छत् तदा कपाटं वृत्तं द्वारं दृष्ट्वा अब्रवीत्, अनावृत्तकपाटं द्वारं देहि। तत्श्रुत्वा विद्योत्तमा सहर्षम् अपृच्छत्, अस्ति कश्चित् वाग्विशेषः? कालिदासः पत्न्या उच्चारितेषु पदेषु एकैकं पदम् आदाय एकैकं काव्यं रचितवान्। कुमारसम्भवं, मेघदूतं, रघुवंशम्। अस्ति शब्देन कुमारसम्भवम्। अस्तुत्तरस्यां दिशि देवतात्मा हिमालयो नाम नगाधिराज। पूर्वापरो तोयनिधिव गाह्य स्थितपृथिव्या इव मानदण्डः। कश्चित् शब्देन मेघदूतं, कश्चित् कान्ता विरहगुरुणा स्वाधिकारात् प्रमत्तः शापेनास्तङ्गतमित महिमा वर्षभोग्येन भर्तुः।
वाग्शब्देन रघुवंश महाकाव्यम। वागर्थाविव संपृक्तौ वागर्थ प्रतिपत्तये जगत पितरौ वंदे पार्वती परमेश्वरौ। कालिदासः सर्वसंस्कृतकवीनाम् अग्रणीया सन्ति। स भारतीय शेक्सपियर इत्याख्यायते। कालिदासः महाकाव्य, गीतिकाव्य, रूपकेति त्रिविध काव्यस्य कर्ता आसीत्। कालिदासस्य सप्तग्रन्था सन्ति। काव्यचतुष्टयं नाटकत्रयं च कालिदास रचितमिति। काव्यचतुष्टये रघुवंश महाकाव्यं, कुमारसंभव महाकाव्यं, ऋतुसंहारं, मेघदूतं च। नाटकत्रयेषु मालविकाग्निमित्रं, विक्रमोर्वशीयम्, अभिज्ञानशाकुन्तलं च। रघुवंश महाकाव्यम् 19 सर्गात्मकं महाकाव्यम् अस्ति। अस्मिन् महाकाव्ये महाराज रघोर्वंशस्य कथा निबद्धा। न केवलं कालिदासस्य काव्येषु अपितु समग्र संस्कृत साहित्ये रघुवंशम् उत्कृष्ट महाकाव्यं विद्यते। कुमारसंभव महाकाव्यं 17 सर्गात्मकं महाकाव्यम् अस्ति। अस्मिन् महाकाव्ये शिवपार्वत्याः पाणिग्रहणस्य, कुमारकार्तिकेयजन्म वर्णनं, तारकासुरवधस्य च कथा वर्तते। अस्य महाकाव्यं कालिदासस्य कलाया सुन्दरसृष्टिः विद्यते। ऋतुसंहारं षट्सर्गात्मकं गीतिकाव्यम् अस्ति। अस्मिन् काव्यस्य 6 सर्गेषु 6 ऋतवः यथाक्रमं वर्णिताः। मेघदूतं कालिदासस्य विश्वप्रसिद्धं गीतिकाव्यम् अस्ति। अस्मिन् काव्ये कुबेरकोपभाजन यक्षस्य प्रणयकथा अस्ति। कथा पूर्वमेघ उत्तरमेघ नामक भागद्वये वर्णितम् अस्ति। प्राकृतिकदृश्यै सह मानवीया भावा वर्णनम् अस्ति। मालविकाग्निमित्रं 5 अंकात्मकं रूपकम् अस्ति। अस्मिन् रूपके शुंगवंशीयस्य राज्ञः अग्निमित्रस्य मालविकाया सह कृता प्रेमकथा एव निबद्धा अस्ति। विक्रमोर्वशीयं कालिदासस्य 5 अंकात्मकं रूपकम् अस्ति। अस्मिन् रूपके उर्वश्या सह कृता प्रेमकथा एव निबद्धा अस्ति। अभिज्ञानशाकुन्तलं कालिदासस्य 7 अंकात्मकं रूपकम् अस्ति। अस्मिन् रूपके दुष्यन्तशकुन्तलाया प्रेमकथा एव निबद्धा अस्ति। भारतीया वैदेशिकाश्च विद्वांसः अभिज्ञानशाकुन्तलस्य मुक्तकण्ठेन प्रशंसां कृतवन्तः। इदं कालिदासस्य सर्वोत्कृष्टनाटकम् अस्ति। अत एव कथितं काव्येषु नाटकं रम्यं तत्र रम्या शकुन्तला तत्रापि च चतुर्थोऽङ्कः तत्र श्लोकचतुष्टयम्। कालिदासस्य सर्वास्वपि रचनासु उपमा अलंकार बाहुल्यं दृश्यते। अस्य लौकिका शास्त्रीयाश्च उपमा अतीव मनोहरा सन्ति। अतएव अस्योपमा विषये विदुषाम् एकमत्यमस्ति। उपमा कालिदासस्य
भारवेरर्थगौरवं नैषधै पदलालित्यं माघेशन्ति त्रयो गुणः। कालिदासस्य शकुन्तला नाटके चतुर्थाङ्के श्लोकचतुष्टयस्य लालित्यं सर्वे विद्वांसः स्वीकुर्वन्ति। चतुर्थाङ्के 6, 9, 17, 18 श्लोकानि श्लोकचतुष्टयं सन्ति। शकुन्तला विदासमये महर्षि कण्वस्य कोमलोद्गारम् अस्ति सन्ति। शृणोतु। यास्यत्यद्य शकुन्तलेतिहृदयं संस्पृष्टमुत्कण्ठया कंठस्तंवितवाष्पवृत्तिकलुषः चिन्ताजडं दर्शनम्। वैक्लव्यं मम तावदीदृशमिदं स्नेहादरण्यौकसः पीड्यन्ते गृहिणः कथं नूतनया विश्लेषदुःखैर्नवैः। पीड्यन्ते गृहिणः कथं नूतनया विश्लेषदुःखैर्नवैः। सप्तश्लोक। अग्रे। पातुं नः प्रथमं व्यवस्यति जलं युष्मास्वपीतेषु या नादत्ते प्रिययण्डनापि भवतां स्नेहेन या पल्लवम्। आद्येव कुसुमप्रसूतिसमये यस्या भवत्युत्सवः सेयं याति शकुन्तला पतिगृहं सर्वैरनुज्ञायताम्। सेयं याति शकुन्तला पतिगृहं सर्वैरनुज्ञायतम्। नवम श्लोक। अग्रे। अंस्मान् साधु विचिन्त्य संयम घना नुच्चैकुलं चात्मना त्वयस्या कथमप्यबान्धवकृता स्नेहप्रवृत्तिं च ताम्। सामान्यप्रतिपत्तिपूर्वकमियं दानेषु दृश्या त्वया भाग्यायत्यमतः परं न खलु तः द्वाच्यं वधूबन्धुभिः। भाग्यायत्यमतः परं न खलु तत् द्वाच्यं वधूबन्धुभिः। सप्तदश। अग्रे। शुश्रूषस्व गुरुं कुरु प्रियसखी वृत्तिं सपत्नी जने पत्युर्विप्रकृतापि रोषणतया मा स्म प्रतीपं गमः।
भूयिष्ठं भवदक्षिणा परिजने भाग्ये स्वनुत्सेकिनी यान्त्येवं गृहिणीपदं युवतयो वामाकुलस्याधयो यान्त्येवं गृहिणीपदं युवतयो वामकुलस्याधयो इति श्लोक चतुष्टयम्। धन्यवादः। जयतु संस्कृतं, जयतु भारतम्।